शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवेदिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् कमण्डलवक्षसूत्राणाधारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामद्योतधारिणं वृषस्कन्धसमारूढं उमादेहार्थधारिणम् अमृतेनात्मदं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतम् नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आदितयेव तीर्थे स्नात्वा उदेत्य शुचिः रजतो ब्रह्मचारी शुक्रवासादेवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत् प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्नादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वजो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु मागुं रक्षन्तु ॐ अग्निर्मे वाचिश्रितः वाहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिताः शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयं मयि अहममृते
अमृतं ब्रह्मणि आत्मात्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनरुत्थानः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोधमशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरोधपशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषट् सर्वकृत्वात्मने अस्त्राय फट् भूर्भुवस्सुवरो विशितिग्रन्थः ध्यानम् आपाताळनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमेशमनिशं रुद्रानपाकाञ्जबन्धाये दीक्षितसिद्धये दुर्बलं विप्रो विविन्देच्छिवम् पीठं यस्य धरित्रे जलधरकलशं लिङ्गमाकाशमूर्तिं नक्षत्रं पुष्पमाल्यं गहनकुसुमं चन्द्रमन्यग्नेत्रम् कुक्षिः सप्तसमुद्रं हिमगिरिशयनं सप्तपादालपादं वेदं वक्त्रं षडङ्गं दशदिशिवसनं दिव्यलिङ्गं नमामि ब्रह्माण्डौ व्याप्तदेहाभसितहिमरुजा भासमाला भुजङ्गैः कण्ठे कालाकमन्दा कलितशशिकला दण्डकोदण्डहस्ताः रक्षा रुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा न प्रयच्छन्तु सौख्यम् ॐ गणानान्त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् ॐ महागणपतये नमः ॐ शंसमे मयस्तमे प्रियञ्चमे न कामस्तमे कामस्तमे सौमनसस्तमे भद्रञ्चमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे द्रविणञ्चमे यन्ताचमे धत्ताचमे क्षेमस्तमे धृतिश्चमे विश्वञ्चमे महस्तमे संविच्छमे ज्ञात्रञ्चमे सोऽष्टमे प्रसोऽष्टमे सीरञ्चमे वयस्तमऋतञ्चमे मृतञ्चमे यक्ष्मञ्चमे नामयश्चमे जीवातुश्चमे दीर्घायुत्वञ्चमे नमित्रञ्चमे भयञ्चमे सुखञ्चमे शयनञ्चमे सूषाचमे सुदिनञ्चमे ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवहुतोतयिषवे नमः नमस्ते अस्तु धन्वने बाहुध्यामुदते नमः यातयिषः शिवतमा शिवं बभूवते धनुः शिवाचव्यायातपदया नो रुद्रमृडया याते रुद्रशिवातनोरघोरा पापकाशिनी तया नस्तनुवासुन्दमया
ईर्षन्दाभिजाकशीः यामिषङ्गिरिषण्डहस्ते विभर्षस्तवे शिवाङ्गिरित्रताम् गुरुवायुगं चेत् पुरुषं जगते शिवेन वचसा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमनासे अध्यवोजदधिवक्ता प्रथमो देवाभिषक् अहेगश्च सर्वान् सर्वास्त्रयानुधान्यः असौ यस्ताम्रो अर्णवुदबभ्रस्वमङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रिता सहस्रशो वै साकुम्भेडयीमहे असौ योपसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतान्यदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो ये अस्य सत्त्वानो हन्येभ्यो करन्नमः प्रमलमञ्जधन्वनस्तमुभयोराग्नियोज्याम् याश्च देहस्तैषवः पराता भगवो वप अवतत्यधनुस्त्वगं सहस्राक्षशते शुधे विषेद्यशल्यानाम् शिवो नः सुमना भव विद्यन्धनकपद्दिनो विशल्यो मानवागुम्भुत अनेशन्नश्येषव आभुरस्य निषङ्गतिः या ते हेतर्मे धृष्टमहस्ते बभूवते धनुः प्रयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने परिते धन्वनो हेतिरस्मान् प्रणक्तु विश्वतः अथो यदि श्रुतिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जनाय त्रिषेमते पथीनां पतये नमो नमो वक्रुहाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हञ्जाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः पुष्टेर्घोषाय गन्धयते पद्येनां पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः खगुभाय निषङ्गिने स्थेनानां पतये नमो नमो निषङ्गिनयुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरणे परिसरायारण्यानां पतये नमो नमः श्रिकाव्यभ्यो जिघागं सद्भ्यो मुष्णतां पतये नमो नमो शिरद्भ्यो नक्तञ्जरभ्यः प्रकृन्दानां पतये नमो नमः उष्णेशिने गिरिजराय कुडुञ्जानां पतये नमो नमः युषमद्भ्यो तन्वाविभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो सुजद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्युद्भ्यस्तवो नमो नमः आसीनेभ्यः शयानेभ्यस्तवो नमो नमः स्वभद्भ्यो जाग्रद्भ्यस्तवो नमो नमस्तिष्ठद्भ्यो धामद्भ्यस्तवो नमो नमः सभाभ्यः सभापतिभ्यस्तवो नमो नमो अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यस्तवो नमो नमः पुगणाभ्यस्त्रिगम्भजेभ्यस्तवो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यस्तवो नमो नमो गादेभ्यो गाधपतिभ्यस्त
गणेभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्धाक्षुल्लकेभ्यस्तवो नमो नमो ऋषिभ्यो ऋषेभ्यस्तवो नमो नमो ऋषेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्सेनानिभ्यस्तवो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमस्तक्षत्रो रथकालेभ्यस्तवो नमो नमः कुणालेभ्यः कर्मालेभ्यस्तवो नमो नमः पुञ्जिष्टेभ्यो निरालेभ्यस्तवो नमो नमः युषकृद्भ्यो धन्वकृद्भ्यस्तवो नमो नमो मृगयुभ्यः स्वनिभ्यस्तवो नमो नमः श्वभ्यश्वपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने दौर्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिभिष्ठाय च नमो मेघोत्तमाय चेरुमदे च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आधवेदाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ध्वाय तावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिधर्याय च नमो याम्याय च क्षेम्याय च नमः पुर्वर्याय च कल्याय च नमः श्लोक्याय च अवधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय तावभिन्दते च नमो वर्मिणे च वरोसिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृगाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च ऋधिमते च नमस्तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काव्याय च नेत्याय च नमः सूत्याय च वदस्याय च नमो नाट्याय च वैजन्ताय च नमः कोप्याय च भद्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमः जीभ्रियाय च तप्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे मधाय च दूरे मधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवचराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आराध्याय च आराध्याय च नमः षष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभात्याय च नमः जरण्याय च प्रपथ्याय च नमः किकुंसिनाय च क्षयनाय च नमः कपर्दिने च पुनस्तये च नमो गोष्ठ्याय च कृष्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च कक्ष्येष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय चोलप्याय च नमः भूर्याय च शून्याय च नमः पर्याय च पर्णशब्दाय च नमो मधुरमानाय च विघ्नते च नमः आक्षिपते च प्रक्षिपते च नमो वक्यधिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हरेभ्यो नमः आमीभक्तेभ्यः प्रापेऽहंसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजि शिवा
रुद्रस्य भेषदीतया नो मृडदेवसे इमागं रुद्राय तपसे कवर्धिने क्षयत्तीराय प्रभरामहे मतिम् यथा नः समद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् वृणानो रुद्रोधनो मयस्कृधिक्षयत्तीराय नमः विधेमते यच्छन्दयोस्तमनुरायते पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अध्वगं मानवुक्षन्तमुदमानवुक्षितम् मानो वधे पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीर्यः मानस्तोकेतनये मान आयुषमानो गोषुमानो अश्वेजुरीर्यः वीरान्मानो रुद्रभावितो वधेत इष्मन्तो नमसा विधेमते आराध्ये गोर्धमुदपूरुषग्ने क्षयत्तीराय सुम्नमस्मे ते अस्तु रक्षाजनो अधिजदेव प्रोह्यताजनः शर्म यच्छद्विवर्हा सुहिश्रुतङ्गद्दशदैयमानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो हन्यन्ते अस्मन्निवमन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तु परिद्वेषस्य दुर्मतिरथायोः अवस्थिनामघवद्भस्तनश्रमेभ्यस्तोकायतनयाय मृडया मीहृष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्यं वधान आचरपिनाकं विप्रदातिः नीलविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेदयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराजीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्याः येषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन्महत्यर्नवेन्तरिक्षे भवाधि नीलग्रीवाशिनिकण्ठाः सर्वादः क्षमाचराः नीलग्रीवाशिनिकण्ठादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु तस्मिञ्जना नीलग्रीवाविरोहिताः ये भूतानामधिपतयो दिशिकासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्पतिरक्षय ऐलवृथायौयुधः ये तीर्थानि प्रचलन्ति श्रुताबन्धोनि शङ्गिनः यदेताबन्धश्च भूयागुंसस्तदिशो रुद्राविधस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिविजेषामन्नं वातो वर्षमिषमस्तेभ्यो दश प्राचे दश दक्षिणा दश प्रदीपेतगोदीजेतोद्भास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्णो यश्च नोऽत्यर्थितं वोडम्भे ददामि प्रियम्बके यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीश यो रुद्रो विश्वा भुवनार्वेश तस्मै रुद्राय नमो अस्तु नमोऽस्तु यस्विषस्सु धन्वायो विश्वस्य क्षेति भेजस्य इक्ष्वामहेतो मनसाय रुद्रं नमो प्रत्येवमसुरन्दुरस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेदयो यगुं शिवाभिमर्शनः एते सहस्रमयुधं पासा मृत्यो मत्याय हन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विश्वान्तकः तेनान्येनाप्यायस्व ॐ शान्तिः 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 ॐ
युम्ने वाजेभिरागतम् वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रथितिश्च मे धेतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुरश्च मे प्राणश्च मे पाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महाधीनं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोदश्च मे सहस्रमायुश्च मे जलातमहात्मा च मे धनुश्च मे जन्म च मे वर्म च मे गानि च मे स्थानि च मे परोगंसि च मे शरीरानि च मे ज्येष्ठं च महाधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे भश्च मे देवा च मे महिमा च मे भजिमा च मे प्रतिमा च मे भस्मा च मे कारुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुवधं च मरुद्धं च मरुद्धिश्च मे कृतं च मे कृत्तिश्च मे मतिश्च मे सुमतिश्च मे स्वं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे प्रवीणं च मे यन्ता च मे भक्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे सम्भिच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुजनं च मे ऊर्ज मे सुहृदा च मे भयश्च मे रसश्च मे घृतं च मे भुज मे सख्यश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे नेत्रं च मौद्ध्यं च मे दधिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे भूयवाश्च मे नं च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे धिलाश्च मे बुद्धाश्च मे खल्वाश्च मे गोधूमाश्च मे वसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवालाश्च मे अश्माश्च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शेषं च मे तपुश्च मे श्यामं च मे रोहं च मे अग्निश्च महापश्च मे विरुधश्च महोषधयश्च मे कृष्णपक्षं च मे कृष्णपक्षं च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे विद्युश्च मे भूतं च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च मयिन्द्रश्च मे सोमश्च मयिन्द्रश्च मे सविता च मयिन्द्रश्च मे सरस्वती च मयिन्द्रश्च मे पूषा च मयिन्द्रश्च मे बृहस्पतिश्च मयिन्द्रश्च मे मित्रश्च मयिन्द्रश्च मे वरुणश्च मयिन्द्रश्च मे त्वष्टा च मयिन्द्रश्च मे धाता च मयिन्द्रश्च मे विष्णुश्च मयिन्द्रश्च मे श्विनो च मयिन्द्रश्च मे मरुदश्च मयिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मयिन्द्रश्च मे अन्तरिक्षं च मयिन्द्रश्च मे द्यौश्च मयिन्द्रश्च मे दिशश्च मयिन्द्रश्च मे मूर्धा च मयिन्द्रश्च मे प्रजापतिश्च मयिन्द्रश्च मे गुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च महुपागुंशुश्च मे कल्यापश्च महेन्द्रवायुरश्च मे वैश्वावरुणश्च महाश्विनश्च मे प्रतिप्र
प्रस्थानस्तमे शुक्रस्तमे मन्थेतमहाग्रजनस्तमे वैश्वदेवस्तमे ध्रुवस्तमे वैश्वानरस्तमरुदग्रहास्तमे दिग्राह्यास्तमहेन्द्राग्नस्तमे वैश्वदेवस्तमे मरुत्वदीयास्तमे माहेन्द्रस्तमहादित्यस्तमे सावित्रस्तमे सारस्वतस्तमे भौष्णस्तमे भाग्यवतस्तमे हारियोजनस्तमे विध्वस्तमे बर्हिस्तमे वेदिस्तमे निष्णियास्तमे श्रुतस्तमे तमसास्तमे क्षामानस्तमे स्वरवस्तममुपरवास्तमे धिषवनेतमे द्रोणकलशस्तमे वायव्यानितमे भूतभृच्छमहाधवनीयश्च महात्मे भ्रञ्जमे हविर्धानन्दमे गृहास्तमे सदस्तमे पुरोणाशास्तमे पददास्तमे वभृतस्तमे स्वराकारस्तमे अग्निस्तमे धर्मस्तमे कस्तमे सूर्यस्तमे प्राणस्तमे श्वमेधस्तमे पृथिवी चमे दितिस्तमे दितिस्तमे द्यौस्तमे शक्वरे अङ्गुलयोदिशस्तमे यज्ञेन कल्पन्तामृक्षमे शामतमे स्तोमस्तमे यजस्तमे दीक्षातमे तपस्तमरुदस्तमे व्रतञ्चमे होरात्रयो वृष्ट्याबृहद्रतन्तरे तमे यज्ञेन कल्पेता गर्भास्तमे वत्सास्तमे द्रविस्तमे द्रवीतमे दिव्यवाच्चमे दिव्यौहीतमे पञ्चाविस्तमे पञ्चावीतमे त्रिवत्सस्तमे त्रिवत्सातमे तुर्यवाच्चमे तुर्यौहीतमे पष्ठवाच्चमे पष्ठौहीतममुक्षातमे वशातमर्षभस्तमे देहस्तमे धन्वाञ्चमे धेनुस्तमायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादमे तिस्रस्तमे पञ्चतमे सप्ततमे नवतमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतिस्तमे त्रयोविंशतिस्तमे पञ्चविंशतिस्तमे सप्तविंशतिस्तमे नवविंशतिस्तमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतस्रस्तमे स्तौतमे द्वादशतमे षोडशतमे विंशतिस्तमे चतुर्विंशतिस्तमे अष्टाविंशतिस्तमे द्वात्रिंशत्तमे षट्त्रिंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे द्वादश्च प्रसवश्चाभिरश्च क्रतुश्च सुमश्च मूर्धानव्यश्नेयश्चान्ध्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इदादेवभूर्मनुर्यज्ञे बृहस्पतिवृद्धामदाय सगंसिषद्विश्वे देवासोक्तवादः पृथिविमातर्मामाहिगंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदे देवेभ्यो वाचमध्याजगं शुश्रूषेण्यामनुष्येभ्यस्तम्मा